ओम श्री गुरुभ्यो नमः। हरिः ओम। वक्रतुंड महाकायं सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वतां। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। गुरुवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां श्री दक्षिणामूर्तये नमः। अथ श्री दक्षिणामूर्ति अष्टकम्। विश्वन्दर्पण दृश्यमान नगरी तुल्यन्निजान्तर्गतम् पश्यन्नात्मनि मायया भगिरिवोद्भूतै यदा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवात्वयम् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। बीजस्यान्तरिवाङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुनः माया कल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावीव विजृम्भयत्यभिमहा योगी वयः स्वेच्छया तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। यस्यैव स्फुरणं सतात्मकमसत्कल्पातकं भासते साक्षादत्रमसीति वेतवचसा योगोदयत्याश्रितान् यः साक्षात्करणाद् भवेन् पुनरावृत्तिर्भवाम्भो निबोधितौ तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। नानाचित्रकटोत्तरस्थितमहादीपप्रभास्वरं ज्ञानं यस्य चतुक्षराधिकरण द्वारा बहिः स्पन्दते ज्ञानामीति तमेव पादमनुपा एतः समस्तं जगत् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिसशून्यविदुः श्रीबालान्तजटोपमास्त्वहमिति प्रान्ता प्रसौव्यादिनः मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। रागुग्रस्तदिवाकरेन्द्र सदृशो माया समाच्छादनात् सन्मात्रः करणोपसंहरणतो यो भूत्स सुषुप्तः पुमान् प्रागस्वाप्तसमति प्रबोध समये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। बाल्यातीष्वभिजाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तास्वनुवर्तमानमहमित्यन्तः स्फुरन्दं सता स्वात्मानं प्रकटीकरोति भजताय यो मुत्रया भद्रया तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये।
विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्पन्थतः शिष्याचार्य तदा तया तथैव पितृपुत्रात्मना भेदतः स्वप्ने जाग्रति वाय एष पुरुषो माया परिभ्रामितः तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये पूरं वांशनलो निलोम्बरमः नादो हिमांशु भुमान् इत्यापादिचराचरात्मगमिदै यस्य स्वमूर्त्यष्टकम् नात्यन् किञ्चन विद्यते विमृशदां यस्मात् परस्मात् विभोगो तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये सर्वात्मत्वमिति स्फुटीकृतमिदै यस्मादमुष्मिन् स्तवे तेनास्य श्रवणात् तदर्थमननात् ध्यानात् च सङ्कीर्तनात् सर्वात्मत्वमहाविभूतिसहितं स्याधीश्वरत्वौ स्वतः सिद्ध्येतत् पुनरष्टधा परिणतं चैश्वर्यमव्याहतम् सिद्ध्येतत् पुनरष्टधा परिणतं चैश्वर्यमव्याहतम् इति श्रीमत्परमहंस परिव्रजाकाचार्यस्य श्रीगोविन्द भगवत् पूज्यपादशिष्यस्य श्रीमच्छङ्कर भगवतः कृतौ श्रीदक्षिणामूर्ति अष्टकं सम्पूर्णम्। सौन्दर्यलहरी कर्त्रे सर्वमङ्गलदायिने शङ्कराचार्याय वर्याय यतिराजाय ते नमः। शिवशक्त्या युक्तः यदि भवति शक्तः प्रभवितुम् न चेदेवं देवः न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्जादिभिरपि प्रणन्तुं स्तोतु वा कथमकृतपुण्यः प्रभवति। तनीयां सम्पांसुं तव चरणपङ्गेरुहभवम् विरिञ्चित् सञ्चिन्वन् विरचयति लोकानविकलम्। वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संशुभ्यैनं भजति भसितो धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्या प्रणतजनसौभाग्यजननीं पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः
प्रभवति हि मोहाय महताम् धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तः मलयमरुदायो धनरथः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गाते लब्ध्वा जगदिदमनङ्गो विजयते वनत्काञ्चीदाम करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतशरश्चन्द्रवदना धनुर्बाणान् पाशम् श्रोणिमपि दधाना करतलैः पुरस्तादास्तान्नः पुरमथितुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयाम् भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीम् महीमूलाधारे कमपि मणिपुरे हुतवहम् स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथम् सहस्रारे पद्मे सह रहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगणिभमध्युष्टवलयम् स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः शिवयुवदिभिः पञ्चभिरवि प्रभिन्नाभिः शम्भोः नवभिरविमूल प्रकृतिभिः सदोचत्वारिंशत् वसुदलकलाश्रत्रिवलय त्रिरेकाभिः सार्धं तव चरणकोना परिणदाः त्वदीयं सौन्दर्यं दुहिनगिरिकन्ये दुलयितुम् कवीन्द्राकल्पन्ते कदमभिविरिञ्जि प्रबुदयः यदा लोकौत्सुक्याम् अमरललनायान्ति मनसा तपोभिर्दुष्प्राभम् अभिगिरिससायुज्य पदवी नरौ वर्ष्यांसं नयन विरसन्नर्मसुजडम् तवापाङ्गाल्गे पतितमनुदा वन्ति सदशः कलद्वे निबन्धाः कुचकलसविस्तस्य शिशयागा हडदृड्यत्काञ्चो विगलिततु कुलयुवदयः चिदौषत्पञ्चाशत् विषमधिकपञ्चाशदुदगे हुदा चेत्वा षष्टिः चतुरधिकपञ्चाशतनिः देवेद्विष्टत्सिं त्रिंशत् मनसि च सदुषष्टिरिधिये मयूकास्तेषामप्युपरिदवपादा भुजयुगम् तरज्योत्स्ना शुद्धां
शशियुत जडाजूडमगुडां वरत्रासात्राणस्फटिककटिका पुस्तककरां सकृन्नत्वा नत्वा कदमिव सदां सन्निधतते मधुक्षीरात्राक्षा मधुरिमः पुरिना पणिदयः रवीन्द्राणां सेदः कमलवनबालादबरुचिं भजन्ते ये सन्दः सदिशि तरुणामेव भवति विरिञ्जिप्रेयस्याः तरुणधरशृङ्गारलहरीं कबीराभिर्वाग्भिः विदधति सदां रञ्जनमणिं सावित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वचिं यात्याभिस्त्वां सहजननि सञ्जिन्दयदयः सकर्ता काव्यानां भवति महदां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमला मोदमधुरैः धनुच्छायापिस्ते तरुणतरणी श्रीसरणिभिः दिवं शर्वामुर्वीम् अरुणिमणिमग्ना स्मरति यः भवन्त्यस्यत्रस्य वनहरिणशालीननयनाः सहोर्वश्यावश्याः कतिकतिनकीर्वाणकनिकाः मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य तददः हरातं नोयत्यः हरमहिषिते मन्मदकलां स सत्यसंशोभं नयति वनिता इत्यतिलघु त्रिलोकीमाप्यासु प्रमयति रवीन्दुस्तनयुगाम् किरञ्जीमङ्गेभ्यः किरणनिगुरुम्बामृदरसं हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः स सर्पाणां दर्भं शमयति सकुन्दादिवैव वरपृष्ठान् दृष्ट्या सुगयति सुधाधारशिवया तडिल्लेखातन्वीं तपनशशिवैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तः दधति परमाह्लादलहरीं भवानी त्वन्दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतो वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वन्तस्मै दिशसि निजसायुज्य पदवीं मुकुन्दब्रह्मेन्द्रस्फुटमकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोः अपरमपि शङ्के कृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभन्त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूटालमकुटं जगत्सूते धाता हरिरवतिरुत्रः क्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं दतितमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे
भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादो त्वकनमणिपीठस्य निकटे स्थिता हेते शश्वत्मुकुलितकरोथं समकुट आहा विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशङ्कीनाशः भजति धनतो यादि निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पः शिल्पं सकलमपि मुद्रा विरचना गदिः प्रातक्षिण्यक्रमणमसनमशनात्याहुतिविधिः प्रणामः सौवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायः तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रदिभयजरा मृत्युहरिणीं विभत्यन्ते विश्वे विधिशतमगाध्यान् दिविशतः करालै यत्क्ष्वेलं कबलितवतः कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटौ वैरिञ्चं परिहरपुरः कैडबभितः कठोरे कोटीरे स्खलसि जहिजं भारिमकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तेर्विजयते स्वदेहोद्बूधाभिः घृणिभिरनिमात्याभिरभितः निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं त्रिनयतः महासौवर्ताग्निः विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सहलमतिसन्धाय भुवनं सिद्धस्तत्तत्सिद्धि प्रसवपरतन्त्रैः पशुपतिः पुनत्वन्निर्बन्धात् अखिलपुरुषार्थैः गणना स्वतन्त्रं ते तन्त्रं शिथितलमवातीतरति तं शिवः शक्तिः कामः स्मरोऽहं सशक्रः तदनु च परामारहरयः अमीहृल्लेखापिः त्रिषुभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरय्यो निर्लक्ष्मीं त्रिदयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिकृतधारा उदिशतैः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुपयुगं तवात्मानं मन्ये भगवति नवात्मानमनखम् अधशेषशेषी ययमुभयसाधारणतया चितः सम्पन्थो वां समरसपरानन्दपरयोः मनस्वं व्योमत्वं मरुदसि मरुत्सारधिरसि त्वमापत्वं भूमिः
त्वयि परिणताय न हि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चितानन्दाकारं शिवयुवतिभावेन बिभृषे तवाज्ञाचक्रस्थं तबनशशिकोटीत्युदिधरम् परं शम्भो वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिसुचीनामविषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते स्फटिकविशधौ व्योमजनकम् शिवं सेवे देवी अपि शिवसमानौ व्यवसिता ययोः कान्त्या यान्त्याः शशिकिरणसारूप्य शरणेः विदूतान्धत्वान्ता विलसति चकोरीव जगति समुन्मीलत्संवे कमलमकरन्दैः रसिकम् भजेऽहं सत्वं त्वं किमपि महतां मास सचलम् यदा लाभातष्टादशकुनिदविद्या परिणतिः यदा तत्थे दोषा गुणमखिलमभ्यभय इव तव स्वातिष्ठानि हुदवहम् अतिष्ठाय निरतम् तमीडे सौवर्थम् जननि महतीं तां च समयाम् यदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति तडित्वन्तं सत्या तिमिरपरिबन्धे स्फुरणया स्फुरन्नानारत्ना भरणपरिणद्धेन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे तवाधारे मूले सहजमययालास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उदयविधिमुत्तिष्य तयया सनाथाभ्यां जङ्गे जनकजननी मज्जकथितम् कतैर्माणिक्यत्वं गगनमणिभिः सान्द्रगठितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः शनिडे यच्छाया चूर्ण शपलं चन्द्रशकलं धनुषौनासीरं किमिति न निबध्नाति धिषणाम् धुनादुद्ध्वान्तः स्तुलिततलितेन्दीवरवणं घनस्निग्धाश्लक्ष्णन् चिकुरनिकुरुम्बन् तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसः वसन्त्यस्मिन् मन्ये वलमथ नवाटी विटपिनाम् धनो दुःखे मन्नः तव वदन सौन्दर्यलहरी परिवाहस्रोतस् सरणिरिव सीमन्द सरणिः
वहन्ति सिन्दूरं प्रबलकबरी भारतमिरत् विषां कृतमिव कृतमिव निवाणा निवीणार्ककिरणम् अरालस्वाभाव्याद् अलिकलभसा श्रीभिरलकैः परीतन्ते वक्त्रं परिहसति पङ्केरुरुचिं तरस्मेरे यस्मिन् अशनरुचि किञ्चल्करुचिरे सुगन्धौ मात्यन्ति स्मरदहन चक्षुर्मथुलिकः ललाटल्लावण्यद् युतिविमलमाभाति तव यत् द्वितीयन्तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्यासात् उभयमपि सम्भूय च मिथः सुधालेपश्यूतिः परिणमतिराकाहि मकरः भ्रुवौ भुङ्ने किञ्चित् भुवनभयभङ्गौ व्यसनिनि त्वदीये नेत्राभ्यां मदनुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्येत् धनुर्मन्ये सव्ये तरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्तनगयति निगूढान्तरमुमे अगसूते सव्यन् तव नयनमर्कात्मकतया त्रियामा वामन्ते सृजति रजनीनायकतया तृतीयादे दृष्टिः तरतलितहेमाम्बुजरुचिः समाधत्ते सत्यां दिवसनिशयोरन्तरचिरम् विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा किमपि मथुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तार विजये ध्रुवं तत्तन्नामव्यवहरण योग्या विजयते कवीनां सन्दर्भस्तबकमकरन्दरसिकं कटाक्षौ याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गात् अलिकनयनं किञ्चितरुणम् शिवे शृङ्गारार्द्रा तचितरचने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुहसौभाग्यजयिनी सखीचुस्मेराते मयि जननि दृष्टिश्च करुणा गते कर्णाप्यर्णं गरुदैव पश्माणि ददति पुराम्बे तुच्चित्त प्रशमर सवित्रावणपले
इमे नेत्रे गोत्रा करपतिकुलोत्तञ्च कलिके तवा कर्णाकृष्टस्मरचरविलासं कलयतः विभक्त्रैवर्ण्यं व्यधिकरितनीलाञ्चनतया विबाधित्वन्नेत्र त्रिदयमितमीशानदयिते पुनस्त्रष्टुं देवान् द्रिहिणहरिरुद्रानुपरतान् रजःसत्त्वं बिभ्रस्त्वम् इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीनहृतये दयामित्रैनेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तबनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनकम् निमेषोन्मेषाभ्यां प्रलयमुतयै याति जगति तवेत्याहुः सन्दः तरणिधरराजन्यतनये त्वतुन्मेषा जातं जगदि तमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषात् तवर्षः तवापर्णे कर्णे जबनयन पैशून्यचकिताः निलीयन्ते तोये नियतमणिमेषाशपरिकाः इयञ्जश्रीभर्त चतपुटकवाटं कुवलयं जगादिप्रत्यूषे निशिशविकटस्य प्रविशति दृशाद्रागीयस्य दरदलितनीलोत्पलरुचा तवीयां सन्दीनं स्नपय कृपया मामविशिवे अनेनायन्तन्यः भवति न च ते हानिर्यता वने वाहं एव समकरनिपातो हिमकरः अरालन्ते पालीयुकलमकराजन्यतनये न केशामादत्ते कुसुमचरकोतण्डकुतुकम् चिरक्षीणो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अमाङ्गव्यासङ्गः दिशति चरसन्तानदिशनाम् स्फुरत्तण्डाभोगः प्रतिपतितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमितं मन्मथरथम् यमारुह्य दृह्य द्यविनिरतमर्गेन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्या सुक्तिः अमृतलहरी कौशलहरिः बिभन्त्या शर्वाणि श्रवणचुलुकस्यामविरलम् समत्कारश्लाका चलितशिरसः कुण्डलकणः जनत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते असोनासा वंशः दुगिनगिरिवंशत्वजपटि त्वदीयो नीतीय फलद्बल अस्माकमुचितं वहन्यन्दर्मुक्ताः शिशिरकरनिश्वासकलितं समृत्या यत्तासां बहिरपि समुक्ता मणिधरः प्रकृत्या रत्यायाः तव सुतति तत्तच्छत् रुचेः प्रवक्षे दातृच्छं जनयतु फलौ विद्रुमलथा न बिम्बं तद्बिम्बं प्रतिफलनरागादृतरुणितं तुलामध्यारूढं गतमिव विरच्चेदकलया
स्मितस्नोस्नाजालं तव वदनचन्द्रस्य पिबता चकोराणामासे अधिरसदया सुञ्चुमडिमा जटिमा अदस्ते सीतांशोः अमुदलहरीमाम्ररुचयः पिबन्ति स्वच्छन्दं निशि निशि काञ्चिगतिया अविच्छान्तं पर्युः गुणगणकताम्रेडन जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदक्रासीनायाः स्फटिकदृशतच्च विमये सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्य अपहृतशिरस्तैरकवचिभिः निवृत्तै चाण्डां च त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रो वेद्रैः शशिविशतः कर्पूरशकला विलीयन्ते मादक तव वदन ताम्बूलकफलाः विभञ्च्या गायन्ति विविधमपतानं पशुपतेः त्वया रक्ते वक्तुं चलितशिरसा साधु वशने त्वदीयै माधुर्यै अपलपितदन्त्री कलरवा निजां वीणावाणी निशुलयति शोलेन निवृतम् कराग्रेण स्पृष्टं दुहिनगिरिना वत्सलदया गिरिचेनोतस्त्वं मुकुरतरपानाकुलदया कराख्याज्ञं शम्भोः मुकुरवृत्तं गिरिसुते कदङ्कारं भ्रूमक तव शिवपौवं व्यरकितम् कुजालेशा नित्यं पुरतमैथुकण्ठकवती तव ग्रीवा तत्ते मुखकमलनालाश्रियय्यं त्वसत्वेता काला करुबकुलजम्बालमलिना मृडालीला नित्यं वहति यततो हारलतिका कलेरेकास्तिस्रः कतिकमनकीटैकनिपुणे विवाहव्यादत्त प्रगुणगुणसंज्ञा प्रतिभुवः विराजन्ते नाना वितमधुररागाकरभुवा तृणायङ्क्रामाणा सिदिनयमसीमान विवधे मृणालीं वृत्वीनां तव भुजलतां तरुणां चतुर्भि सौन्दर्यं सरसि भवः सौदिवदनैः नगप्ये सन्दर्श्यन् प्रथममतनादन्दरिकभो करिभोः चतुर्नाशिष्टाना सम अपयहस्तार्पणधिया नखानामुद्योदैः नवनलिनरागौ विकसताम् कराणां ते कान्तिं कथयामः कथमुमे तया चित्वा काम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मी चरणतरलाक्षारसचनम् समञ्जीवी स्कन्दः शिवदनबीजं स्तनयुगं तदेदन्नः केतं हरतु सततं प्रस्नुतमुखम् यथा लोक्याशङ्काकुलितहृदयो हाजनकः सकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति अमूते वक्षोजावमृतरसमानिक्यकुतुपौ न संशेषस्तन्तः न कपति पताके मनसि नः कृपन्तौ तौ यस्मात्
अदितवधू शङ्करसितौ कुमारावध्यापि सरितवदन क्रौञ्चदलनौ वहत्यम्बस्तम्भे रमतनुजकुम्भप्रकृतिभिः समारब्धा मुक्ता कमलां हारलतिकाम् कुचा भोगो बिम्बाधररुचितिरन्त सफलिताम् प्रतापव्यामिश्रां पुरतमयदुःकीर्तिविवतः तव स्तन्यं मन्ये धरणिधरकन्ये नृतयतः दयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यज्ञे कवीना प्रौढानामजति कमनीयः कवयिता हरक्रोधज्वाला वलितिरवलीधेन वपुषा कबीरेतेनाभि सरसीकृतसङ्गो मनसि सह समुद्धतौ तस्मात् सचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिः यदेतत्कालिन्ती तनुदरतरङ्गाकृतिशिरे कृषि मध्ये किञ्चित् जननि तव यत्आतिश्रुतियां विमत्तादन्योन्यं कुचकलशयोरन्तरगतम् धनुबुधौ व्योम प्रविशति वनाभिं कुहरिः शिरो गङ्गावर्तक स्तनमुकुलरोमावलिलता कलावालङ्कुन्तं कुसुमशरतेजोहुतभुजः रतेर्लीलाकारं किमपि तव नाभिर्गिरिसुते तिलद्वारं सिक्ते गिरिशनयनां विजयते नितर्गक्षीणस्य स्तनतटपरेण क्लमजुषः नमन्मूर्तेर्नारीतिरकशनकैस्तृत्यतैव चिरन्ते मत्यस्य त्रिदितदरिणीतीरतरुणा समावस्थास्तेन्दक भवतु कुशलं शैलतनये कुचौ सन्त्यस्तित्यः तदिकडितकूर्पासवितुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रादुम्भङ्गात् अलमिति वलग्नं तनुभुवात् वितानस्तन्देवी हरिवल्लभली वल्लिभिरिव गुरुत्वं विस्तारं क्षितिधरभिः पार्वती निजात् निदम्बादाचित्य त्वयि हरणरूपेण निदते अतस्ते विस्तीर्णः गुरुरयमशेषां वसुमती निदम्ब प्राग्भारः स्थगयति लघुत्वन्नयति च हरीन्द्राणां सुन्नान् कनककदलीकाण्डपडलीम् उभाभ्यां मोरुभ्याम् उभयमभि निर्जित्य भवति सुवृद्धाभ्यां बत्युः प्रणद्य कडिनाभ्यां गिरिसुते विदिग्जे जानुभ्यां विप्तकरिकुम्भद्वयमसि पराजेतुं रुद्रं त्रिगुणरर सरकर्भौ गिरिसुते निशङ्गौ जङ्गेते विषमविशिकोपाडमकृत यदग्रे दृश्यन्ते दशशरफलापादयुगली नगाकृच्छत्मानः सुरमकुटशानैकनिशिताः श्रुतीनामूर्तान् ददति दवयौ शेखरदया
ममाप्येदौ मादः शिरसि दयया देहि चरणौ ययोपाद्यं पादः पशुपति जडाजूटतटिनी ययो लाक्षा लक्ष्मीः अरुणहरिचूडामणिरुचिः नमो वागं ब्रूमः नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदबल कङ्गेरितरवे मृषा कृत्वा कोत्रस्खलनमतवैलक्ष्म्यनमिदं ललाटे भर्तारं चरणकमले ताडयति ते शिरातन्तशल्यं दहन कृतमुन्मूलितवदा तुलाकोडिवाग्नैः किलिकिलितमीशानरिपुणा हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायान्नित्राणं निशिशरमपागे च विशदौ वरलक्ष्मीपात्रं श्रियमदि सृजन्तौ समयिनां सरोजन्त्वत्पादौ जननि जयदश्चित्रमिह किम् पदन्ते कीर्तीनां प्रपदमपदन्ते विविपदां कदन्नीतं सद्भिः कठिनकमटीकर्परतुलां कदौ वा बाहुभ्यमुपयमनकाले पुरपिता यदा दायान्यस्त्यं दृशति दयमानेन मनसा नगैर्नागस्त्रीणां करकमलसङ्कोच शशिभिः तरूणां दिव्यानां असतैव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराक्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिष मन्हाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् अमन्तौ सौन्दर्यप्रकरमकरन्दौ विकिरति तवास्मिन् मन्दार स्तबकशुभके यातु चरणे निमज्जन्मञ्जीवः करणचरणताम् पतन्यासक्रीडा परिचयमिवारब्धु मनसः सकलन्तस्ते खेलम् भवनकलहं सा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणिदच्छलादा चक्षाणं चरणकमलञ्चारुचरिते गतास्ते मञ्जत्वं दृगिणहरिरुद्रेश्वरभृतः शिवस्वच्छाया घटितकपट प्रच्छदपटः त्वदीयानां भासां प्रतिफलनग्रागारुणतया शरीरी शृङ्गारः रसैव दृशान्तोक्तिकुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशतु फलशोभाकुचतटे भृशन्तन्वी मध्ये पृथुरुरसिचारोगविषये जगत्रातुं शम्भोः जयति करुणा काचितरुणा कलङ्कः कस्तूरी रजनिकरबिम्बञ्जलमयम् कलाभिः कर्पूरैः मरकदकरण्डन्निपीडितम् अधस्त्वद्भोगेन प्रतिदिनमिदं रिक्तगुहरम्
विधिर्भूयो भूयो निपीडयति नूनं तव कृते पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्यामर्यादा तरलकरणानामसुलभा तथा हेते नीताः शतमखमुखा सिद्धिमतुला तव द्वारो भान्दस्थिभिरमणिमाध्यापि रमराः कलत्रौ वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पथिः कैरभिधनैः महादेवं हित्वा तव सति सती नाम चरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुगिण गृहिणीमागमविदः हरेः पत्नीं पद्मां हरसहचरीमत्रितनयाम् तुरीया कापि त्वं दुरधिगमनि सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मातः कथय कलितालक्तकरसं पिबेयौ वेद्यार्थी तव चरणनिर्नेजनचलम् प्रकृत्या मूकानाम् अपि च कविता कारणतया कदा दत्ते वाणी मुखकमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरिसपत्तो विहरते रतेः पादिव्रत्यं शिथिलयति रम्येन वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशौ व्यधिकरः परानन्दाभिक्यं रसयति रसन्त्वद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूदेश्चन्द्रोपलजल लवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधि सौहित्यकरणं त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियम् त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियम् तव जननि वाचां स्तुतिरियम् इति श्रीमत्परमहंस परिव्राजकाचार्यस्य श्री गोविंद भगवत्पूज्यपाद शिष्यस्य श्रीमच्छङ्कराचार्य भगवतकृतौ सौन्दर्यलहरी सम्पूर्णम् ॐ तत्सत्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। ब्रह्मणे स्वाप्रसाद सिद्धिरस्तु समर्पयामि आजमनीयं समर्पयामि। सिद्धिरस्तु समर्पयामि आजमनीयं समर्पयामि। सर्वमङ्गलमाङ्गल्ये श्री सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। कात्यायनाय विद्महे कन्याकुमारी धीमहि
तन्नो दुःख्य प्रचोदयात् देहि धनं देहि कीर्तिं देहि सर्वसौभाग्यं देहि नैर्मणीयं समर्पयामि ऐश्वर्यविनाशनं दर्शयामि ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् ॐ शान्ति शान्ति शान्तिः ಧನ್ಯವಾದಗಳು ಮಾತಾ.